Ram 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 Sarvebhyah. Welcome to class 69 of Learning to Chant Sriman Narayanam. We shall begin. Gurureva gatirgurumeva bhaje gurunaiva sahasmi namo gurave na guroh paramam shishurasmi guroho matirasti gurau mama pahi guro Shrikanto matulo yasya janani sarvamangala janaka shankaro devaha tam vande kunjarananam पीताम्बरं करविराजित शङ्खचक्र कौबोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं पातालयेशमनिशं हृदि भावयामि. Last class, the 36th Dashakam, the full recording that I did not fully get recorded because of the internet connections. So I will only revise complete Dashakam 36 now. अथ षट्त्रिंशत्तमं दशकम् अत्रेः पुत्रतया पुरा त्वमनसूयायां हि दत्ताभिधः जातः शिष्यनिबन्धतन्द्रितमनाः स्वस्थश्चरन् कान्तया दृष्टो भक्ततमेन हेहयमहीपालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय ददिथ स्वेनैव चान्ते वधम् सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतं ब्रह्मद्वेषितदाखिलं नृपकुलं हन्तुं च भूमेर्भरम् सञ्जातो जमदग्दितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदा त्वजेष्ववरजः पित्रो रथाः सम्मदम् लब्धाम्नाय गणश्चतुर्दशवया गन्धर्वराजे मनाक् आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया ताताज्ञातिगसोदरैः सममिमां छित्त्वाथ शान्तात् पितुः तेषां जीवनयोगमापितवरं माता च ते दाद्वरान् पित्रा मातृमुदेस्तवा हृतवियद्धेदोर्नादाश्रमात् प्रस्थायाथ भृगोर्गिरा हिमगिरावाराध्य गौरीपतिम् लब्ध्वा तत्परशुन्तदुक्तदनुजच्छेदी महास्त्रादिकम् प्राप्तो मित्रमथाकृतव्रणमुनिं प्राप्यागमस्वाश्रमम् आखेटोपगतार्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गाङ्क्रेतुं सचिवन्ययुङ्क्तकुधिया तेनापि रुन्धन्मुनिः गाङ्क्रेतुं सचिवन्ययुङ्क्तकुधिया तेनापि रुन्धन्मुनिः प्राणक्षेपसरोषगो हत च मूचक्रेण वत्सो हृतः शुक्रोज्जीवित तातवाक्यचलित क्रोधोऽथ सख्या समं बिभ्रध्यातमहोदरोपनिहितं चापं कुठारं शरान् आरूढः सह वाहयन्त्रिकरथं माहिष्मतीमाविशन् वाग्भिर्वत्समदाशु शिक्षितिपतौ सम्प्रास्तुथाः सङ्गरम् पुत्राणामयुतेन सप्तदशभिश्चाक्षौहिणीभिर्महासेनानीभिरनेकमित्रनिवहैर्व्याजृम्भिता योधनः सद्यस्त्वत्ककुठारबाणविदलन्निःशेषसैन्योत्करः भीतिप्रद्रुत नष्टशिष्टतनयस्त्वामापतद्धेहयः लीलावारित नर्मदा जलवलल्लङ्केश गर्वापहः
श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रास्त्रं निरुन्धन्नमुम् चक्रे त्वय्यथ वैष्टवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा ध्यायन्तं चित सर्वदोषमवधीः सोगात् परं ते पदम् भूयो मर्षितहेहयात्वजगणैस्तातेह ते रेणुकाम् आघ्नानां हृदयन्निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् ध्यानानीतरथायुधस्त्वमकृथा विप्रद्रुहः क्षत्रियान् दिक्चक्रेषु कुठारयन् विशिखयन् निःक्षत्रियां मेदिनीम् तातोज्जीवनकृन्नृपालककुलं त्रिःसप्तकृत्वो जयन् सन्तर्प्याथ समन्तपञ्चकमहारक्तक्रदौघे पितॄन् यज्ञे क्ष्मामपि काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णो मुन्निहनिष्यतीति शमितो युद्धात् कुमारैर्भवान् न्यस्यास्त्राणि महेन्द्रभूभृतितपस्तन्वन् पुनर्मज्जिता गोकर्णावधिसागरेण धरणीं दृष्ट्वार्थितस्तापसैः ध्यातेश्वासधृतानलस्त्रचकितं सिन्धुं स्रुवक्षेपणात् उत्सार्योद्धृतकेरलो भृगुपते वातेश संरक्ष माम् इति श्रीमन्नारायणीये परशुरामावतारं नाम षट्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते 37th दशकं फर्स्ट 2 श्लोका समोघ अथ सप्तत्रिंशत्तमं दशकं सान्द्रानन्दतनोहरेण नुपुरा दैवासुरे सङ्गरे त्वत्कृता अपि कर्मशेषवशतो जेतेन जाता गतिम् तेषां भूतलजन्मनान्दिति भुवां भारेण दूरार्तिता भूमिः प्राप विरिञ्चमाश्रितपदं देवैः पुरैवागतैः हा हा दुर्जन भूरिभारमथितां पाथो निधौ पातुकाम् एतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुरप्रलापविवशामालोक्य धाता महीम् देवानां वदनानि वीक्ष्य परितो दध्यौ भवन्तं हरे Anna, you're on mute. We'll go to third shloka. I think last time I tried to give two lines, but then the internet connection was not so good. So we will do the full complete third shloka again. ऊचे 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 चाम्बुजभूः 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 अमोनयिसुराः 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 सत्यन्धरित्र्याः
सत्यं धरित्र्याः सत्यं धरित्र्याः वचः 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 नन्वस्याः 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 भवताञ्च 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 रक्षणविधौ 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 दक्षो हि दक्षो हि लक्ष्मीपतिः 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 सर्वे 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 शर्वपुरःसराः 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 वयमितः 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 गत्वा पयोवारिधिम् गत्वा पयोवारिधिम् गत्वा पयोवारिधिम् नत्वा तं नत्वा तं स्तुमहे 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 जवादिति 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 ययुः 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 साकं तवाकेतनम् साकं तवाकेतनम् साकं तवाकेतनम्. The word yayuhu has been put as yuyaha, which is not right. Yayuhu is the right patha. There is a typo on the screen. Uche chambujabhuh ऊचे चाम्बुजभूः ऊचे चाम्बुजभूः अमोनयिसुराः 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 सत्यं धरित्र्यावचः सत्यं धरित्र्यावचः सत्यं धरित्र्यावचः नन्वस्या भवताञ्च नन्वस्या भवताञ्च नन्वस्या भवताञ्च रक्षणविधौ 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 दक्षो हि लक्ष्मीपतिः दक्षो हि लक्ष्मीपतिः दक्षो हि लक्ष्मीपतिः सर्वे शर्वपुरःसराः सर्वे शर्वपुरःसराः सर्वे शर्वपुरःसराः वयमितो गत्वा वयमितो गत्वा वयमितो गत्वा पयोवारिधिम् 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 नत्वा तं स्तुमहे नत्वा तं स्तुमहे नत्वा तं स्तुमहे जवादिति ययुः जवादिति ययुः जवादिति ययुः साकं तवाकेतनम् साकं तवाकेतनम् साकं तवाकेतनम् ऊचे चाम्बुजभूरमूनयि ऊचे चाम्बुजभूरमोनयि ऊचे चाम्बुजभूरमोनयि सुराः सत्यं धरित्र्यावचः सुराः सत्यं धरित्र्यावचः सुराः सत्यं धरित्र्यावचः ऊचे चाम्बुजभूरमूनयि सुराः सत्यं धरित्र्यावचः ऊचे चाम्बुजभूरमोनयि सुराः सत्यं धरित्र्यावचः ऊचे चाम्बुजभूरमोनयि सुराः सत्यं धरित्र्यावचः नन्वस्या भवताञ्च
रक्षणविधौ नन्वस्या भवतां च रक्षणविधौ नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः दक्षो हि लक्ष्मीपतिः दक्षो हि लक्ष्मीपतिः नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे शर्वपुरःसरा वयमितः सर्वे शर्वपुरःसरा वयमितः सर्वे शर्वपुरःसरा वयमितः गत्वा पयोवारिधिम् गत्वा पयोवारिधिम् गत्वा पयोवारिधिम् सर्वे शर्वपुरःसरा वयमितो गत्वा पयोवारिधिम् सर्वे शर्वपुरःसरा वयमितो गत्वा पयोवारिधिम् सर्वे शर्वपुरःसरा वयमितो गत्वा पयोवारिधिम् नत्वा तं स्तुमहे जवादिति नत्वा तं स्तुमहे जवादिति नत्वा तं स्तुमहे जवादिति ययुः साकं तवाकेतनम् ययुः साकं तवाकेतनम् ययुः साकं तवाकेतनम् नत्वा तं स्तुमहे जवादिति ययुः साकं तवाकेतनम् नत्वा तं स्तुमहे जवादिति ययुः साकं तवाकेतनम् नत्वा तं स्तुमहे जवादिति ययुः साकं तवाकेतनम् ऊचे चाम्बुजभूरमूनयि सुराः सत्यं धरित्र्या वचः नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे शर्वपुरःसरा वयमितो गत्वा पयोवारिधिम् नत्वा तं स्तुमहे जवादिति ययुः साकं तवाकेतनम् नेक्स्ट श्लोक 4 अमोघ ते मुग्धानिल ते मुग्धानिल ते मुग्धानिल शालिदुग्ध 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 जलधेः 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 तीरङ्गताः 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 सङ्गताः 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 यावत्त्वत्पद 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 चिन्तनैकमनसः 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 तावत्सः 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 पाथो जभूः पाथो जभूः पाथो जभूः त्वद्वाचं हृदये त्वद्वाचं हृदये
त्वद्वाचं हृदये निशम्य सकलान् निशम्य सकलान् आनन्दयन् आनन्दयन् ऊचिवान् ऊचिवान् आख्यातः आख्यातः परमात्मना परमात्मना स्वयमहम् स्वयमहम् वाक्यं तदाकर्ण्यताम् वाक्यं तदाकर्ण्यताम् ते मुग्धा निलशालि ते मुग्धानिलशालि दुग्धजलधेः दुग्धजलधेः तीरङ्गताः सङ्गताः तीरङ्गताः सङ्गताः यावत् त्वत्पद चिन्तनैकमनसः चिन्तनैकमनसः तावत् सपाथो जभूः तावत् सपाथो जभूः त्वद्वाचं हृदये निशम्य सकलान् आनन्दयन्नूचिवान् आख्यातः परमात्मना स्वयमहं वाक्यम् तदाकर्ण्यताम् तदाकर्ण्यताम् ते मुग्धा निलशालिदुग्ध जलधेस्तीरङ्गताः सङ्गताः जलधेस्तीरङ्गताः ते मुग्धा निलशालिदुग्धजलधेस्तीरङ्गताः सङ्गताः ते मुग्धानिलशालिदुग्धजलधेस्तीरङ्गताः सङ्गताः ते मुग्धानिलशालिदुग्धजलधेस्तीरङ्गताः सङ्गताः यावत् त्वत्पदचिन्तनैकमनसः तावत् सपाथो जभूः
सपाथो जभूः तावत् सपाथो जभूः यावत् त्वत्पदचिन्तनैकमनसस्तावत् सपाथो जभूः यावत् त्वत्पदचिन्तनैकमनसस्तावत् सपाथो जभूः यावत् त्वत्पदचिन्तनैकमनसस्तावत् सपाथो जभूः त्वद्वाचं हृदये निशम्य त्वद्वाचं हृदये निशम्य त्वद्वाचं हृदये निशम्य सकलानानन्दयन्नोचिवान् सकलानानन्दयन्नूचिवान् सकलानानन्दयन्नूचिवान् त्वद्वाचं हृदये निशम्य सकलानानन्दयन्नोचिवान् त्वद्वाचं हृदये निशम्य सकलानानन्दयन्नूचिवान् त्वद्वाचं हृदये निशम्य सकलानानन्दयन्नूचिवान् आख्यातः परमात्मना स्वयम् आख्यातः परमात्मना स्वयम् आख्यातः परमात्मना स्वयम् अहं वाक्यं तदाकर्ण्यताम् अहं वाक्यं तदाकर्ण्यताम् अहं वाक्यं तदाकर्ण्यताम् आख्यातः परमात्मना स्वयमहं वाक्यं तदाकर्ण्यताम् आख्यातः परमात्मना स्वयमहं वाक्यं तदाकर्ण्यताम् आख्यातः परमात्मना स्वयमहं वाक्यं तदाकर्ण्यताम् ते मुग्धा नीलशालिदुग्धजलधे स्थिरङ्गताः सङ्गताः यावत् त्वत्पदचिन्तनैकमनसस्तावत् सपाथो जभूः त्वद्वाचं हृदये निशम्य सकलानानन्दयन्नूचिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तदाकर्ण्यताम् Good. Yes. Shloka number 5. जाने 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 दीनदशां दीनदशां दीनदशाम् अहं दिविशदाम् अहं दिविशदाम् अहं दिविशदाम् भूमेश्च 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 भीमैर्नृपैः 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 तत्क्षेपाय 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 भवामि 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 यादवकुले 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 सोऽहं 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 समग्रात्मना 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 देवावृष्णिकुले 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 भवन्तु कलया भवन्तु कलया भवन्तु कलया देवाङ्गनाः
देवाङ्गनाः देवाङ्गनाः चावनौ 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 मत्सेवार्थं मत्सेवार्थं मत्सेवार्थम् इति त्वदीयवचनम् इति त्वदीयवचनम् इति त्वदीयवचनम् पाथो जभूः पाथो जभूः पाथो जभूः ऊचिवान् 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 जाने दीनदशामहम् जाने दीनदशामहम् जाने दीनदशामहम् दिविशदाम् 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 भूमेश्च भीमैर्नृपैः भूमेश्च भीमैर्नृपैः भूमेश्च भीमैर्नृपैः तत्क्षेपाय भवामि तत्क्षेपाय भवामि तत्क्षेपाय भवामि यादवकुले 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 सोऽहं समग्रात्मना सोऽहं समग्रात्मना सोऽहं समग्रात्मना देवावृष्णिकुले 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 भवन्तु कलया भवन्तु कलया भवन्तु कलया देवाङ्गनाश्चावनौ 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 मत्सेवार्थमिति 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 त्वदीयवचनम् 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 पाथो जभूरुचिवान् पाथो जभूरुचिवान् पाथो जभूरुचिवान् जाने दीनदशामहम् जाने दीनदशामहम् जाने दीनदशामहम् दिविशदां भूमेश्च भीमैर्नृपैः दिविशदां भूमेश्च भीमैर्नृपैः दिविशदां भूमेश्च भीमैर्नृपैः जाने दीनदशावहं दिविशदां भूमेश्च भीमैर्नृपैः जाने दीनदशामहं दिविशदां भूमेश्च भीमैर्नृपैः जाने दीनदशामहं दिविशदां भूमेश्च भीमैर्नृपैः तत्क्षेपाय भवामि यादवकुले तत्क्षेपाय भवामि यादवकुले तत्क्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना सोऽहं समग्रात्मना सोऽहं समग्रात्मना तत्क्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना तत्क्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना तत्क्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवावृष्णिकुले भवन्तु कलया देवावृष्णिकुले भवन्तु कलया देवावृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ
देवाङ्गनाश्चावनौ देवाङ्गनाश्चावनौ देवावृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ देवावृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ देवावृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थमिति त्वदीयवचनम् मत्सेवार्थमिति त्वदीयवचनम् मत्सेवार्थमिति त्वदीयवचनम् पाथो जभूरुचिवान् पाथो जभूरुचिवान् पाथो जभूरुचिवान् मत्सेवार्थमिति त्वदीयवचनं पाथो जभूरुचिवान् मत्सेवार्थमिति त्वदीयवचनम् पाथो जभूरुचिवान् मत्सेवार्थमिति त्वदीयवचनम् पाथो जभूरुचिवान् जाने दीनदशामहं दिविशदां भूमेश्च भीमैर्नृपैः तत्क्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवावृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थमिति त्वदीयवचनम् पाथो जभूरुचिवान् Good. Shloka number 6. Shloka number 6, Amogha. Amogha, can you share the slide? Okay, just a minute. Yeah. Next shloka Ramya will tell. You share the slide. You can tell the shloka following. I think you've shared, right? Shrutva श्रुत्वा कर्णरसायनम् कर्णरसायनम् तव वचः तव वचः सर्वेषु निर्वापित स्वान्तेषु ईशगतेषु तावक कृपा पीयूष तृप्तात्मसु
विख्याते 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 मथुरापुरे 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 किल भवत् किल भवत् सान्निध्य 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 पुण्योत्तरे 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 धन्यां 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 देवकनन्दनां देवकनन्दनां देवकनन्दनाम् उदवहत् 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 राजासः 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 शूरात्मजः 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 श्रुत्वा कर्णरसायनम् श्रुत्वा कर्णरसायनम् श्रुत्वा कर्णरसायनम् तव वचः तव वचः तव वचः सर्वेषु निर्वापित सर्वेषु निर्वापित सर्वेषु निर्वापित स्वान्तेष्वीशगतेषु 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 तावक कृपा तावक कृपा तावक कृपा पीयूष तृप्तात्मसु पीयूषतृप्तात्मसु पीयूषतृप्तात्मसु विख्याते मथुरापुरे विख्याते मथुरापुरे विख्याते मथुरापुरे किल भवत्सान्निध्य किल भवत्सान्निध्य किल भवत्सान्निध्य पुण्योत्तरे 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 धन्यान् देवकनन्दनाम् धन्यान् देवकनन्दनाम् धन्यान् देवकनन्दनाम् उदवहद्राजा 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 सशूरात्मजः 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 श्रुत्वा कर्णरसायनं तव श्रुत्वा कर्णरसायनं तव श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापितः स्वान्तेषु सर्वेषु वचः वचः सर्वेषु निर्वापितः स्वान्तेषु वचः सर्वेषु निर्वापितः स्वान्तेषु ईशगतेषु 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 तावक कृपा पीयूष तृप्तात्मसु तावक कृपा पीयूष तृप्तात्मसु तावक कृपा पीयूष तृप्तात्मसु श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित स्वान्तेष्वीशगतेषु तावक कृपा पीयूष तृप्तात्मसु स्वान्तेष्वीशगतेषु तावक कृपा पीयूष तृप्तात्मसु स्वान्तेष्वीशगतेषु तावक कृपा पीयूष तृप्तात्मसु
श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापितस्वान्तेष्वीशगतेषु तावक कृपापीयूषतृप्तात्मसु श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापितस्वान्तेष्वीशगतेषु तावक कृपापीयूषतृप्तात्मसु श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापितस्वान्तेष्वीशगतेषु तावक कृपापीयूष तृप्तात्मसु विख्याते मथुरापुरे किल विख्याते मथुरापुरे किल विख्याते मथुरापुरे किल भवत्सान्निध्यपुण्योत्तरे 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 विख्याते मथुरापुरे किल भवत्सान्निध्यपुण्योत्तरे विख्याते मथुरापुरे किल भवत्सान्निध्यपुण्योत्तरे विख्याते मथुरापुरे किल भवत्सान्निध्यपुण्योत्तरे धन्यां देवकनन्दनां धन्यां देवकनन्दनां धन्यां देवकनन्दनाम् उदवहद्राजासशूरात्मजः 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 धन्यां देवकनन्दनामुदवहद्राजासशूरात्मजः धन्यां देवकनन्दनामुदवहद्राजासशूरात्मजः धन्यां देवकनन्दनामुदवहद्राजासशूरात्मजः श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापितस्वान्तेष्वीशगतेषु तावक कृपापीयूषतृप्तात्मसु विख्याते मथुरापुरे किल भवत्सान्निध्य पुण्योत्तरे धन्यां देवकनन्दनामुदवहद्राजासशूरात्मजः गुड नेक्स्ट श्लोक अमोघ श्लोक 7 स्क्रीन उद्वाह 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 आवसितौ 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 तदीय सहजः तदीय सहजः तदीय सहजः कंसोऽथ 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 सम्मानयन् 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 एतौ सूततया एतौ सूततया एतौ सूततया गतः पथि रथे गतः पथिरथे गतः पथिरथे व्योमोत्थया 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 त्वद्गिरा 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 अस्याः
अस्याः अस्याः त्वाम् दुष्टम् त्वामतिदुष्टम् त्वामतिदुष्टम् अष्टमसुतः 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 हन्तेति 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 हन्तेरितः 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 सन्त्रासात् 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 स तु हन्तुम् स तु हन्तुम् अन्तिकगताम् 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 तन्वीम् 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 कृपाणीमधात् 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 The first word is Udvaha Avasitau only. Avasitau, not Avasitau. I first said Avasitau. Avasitau, and there is no Mahaprana. I think somebody is asking whether there is a Mahaprana there. So Avasitau is Alpa Prana. Udvaha Avasitau उद्वाहावसितौ उद्वाहावसितौ तदीयसहजः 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 कंसोऽथ सम्मानयन् कंसोऽथ सम्मानयन् कंसोऽथ सम्मानयन् एतौ सूततया एतौ सूततया एतौ सूततया गतः पथिरथे गतः पथिरथे गतः पथिरथे व्योमोत्थया त्वद्गिरा व्योमोत्थया त्वद्गिरा व्योमोत्थया त्वद्गिरा अस्यास्त्वामति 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 अतिदुष्टमष्टमसुतः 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 हन्तेति हन्तेरितः हन्तेति हन्तेरितः हन्तेति हन्तेरितः सन्त्रासात् सतो सन्त्रासात् सतु सन्त्रासात् सतु हन्तुमन्तिकगताम् हन्तुमन्तिकगतान् हन्तुमन्तिकगताम् तन्वीं कृपाणीमधात् तन्वीं कृपाणीमधात् तन्वीं कृपाणीमधात् उद्वाहावसितौ तदीयसहजः उद्वाहावसितौ तदीयसहजः उद्वाहावसितौ तदीयसहजः कंसोऽथ सम्मानयन् कंसोऽथ सम्मानयन् कंसोऽथ सम्मानयन् उद्वाहावसितौ तदीयसहजः कंसोऽथ सम्मानयन् उद्वाहावसितौ तदीयसहजः
कंसोऽथ सम्मानयन् उद्वाहावसितौ तदीयसहजः कंसोऽथ सम्मानयन् एतौ सूततया गतः पथि एतौ सूततया गतः पथि एतौ सूततया गतः पथि रथेभ्योमोत्थया त्वद्गिरा रथेभ्योमोत्थया त्वद्गिरा रथेभ्योमोत्थया त्वद्गिरा एतौ सूततया गतः पथि रथेभ्योमोत्थया त्वद्गिरा एतौ सूततया गतः पथि रथेभ्योमोत्थया त्वद्गिरा एतौ सूततया गतः पथि रथेभ्योमोत्थया त्वद्गिरा अस्यास्त्वामतिदुष्टमष्टमसुतः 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 हन्तेति हन्तेरितः हन्तेति हन्तेरितः हन्तेति हन्तेरितः अस्यास्त्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः अस्यास्त्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः अस्यास्त्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासात् स तु हन्तुमन्तिकगताम् सन्त्रासात् स तु हन्तुमन्तिकगताम् सन्त्रासात् स तु हन्तुमन्तिकगताम् तन्वीं कृपाणीमधात् तन्वीं कृपाणीमधात् तन्वीं कृपाणीमधात् सन्त्रासात् स तु हन्तुमन्तिकगतान् तन्वीं कृपाणीमधात् सन्त्रासात् स तु हन्तुमन्तिकगतान् तन्वीं कृपाणीमधात् सन्त्रासात् स तु हन्तुमन्तिकगतान् तन्वीं कृपाणीमधात् उद्वाहावसितौ तदीयसहजः कंसोऽथ सम्मानयन् एतौ सूततया गतः पथि रथेभ्योमोत्थया त्वद्गिरा अस्यास्त्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासात् स तु हन्तुमन्तिकगतान् तन्वीं कृपाणीमधात्. Very good. I think that is enough for today. I will repeat all the 7 shlokas of this Dashakam. We are on the way to Chennai, so I am somewhere in the petrol bunk. I am sitting and taking this class, so that is why the background and lighting is all different. If any of you want to meet us in Chennai, then you can mail me, and we'll be there for the next 4 days. From between Monday and Wednesday, you can probably come and meet us. I hope all of you can hear. In Chennai, whoever is there and you wanted to meet us physically, you mail me. I will tell you the address later. We'll be in Mylapore mostly, so you can mail me. The mail address is there given below. We can meet in Chennai. Anyway, now I will repeat the first 7 shlokas for revision's sake. अथ सप्तत्रिंशत्तमं दशकं
सान्द्रानन्दतनो हरे ननु पुरा दैवासुरे सङ्गरे त्वत्कृता अपि कर्मशेषवशतो ये तेन याता गतिम् तेषां भूतलजन्मनान्दिति भुवां भारेण दूरार्दिता भूमिः प्राप विरिञ्चमाश्रितपदं देवैः पुरैवागतैः हा हा दुर्जन भूरिभारमथितां पाथो निधौ पातुकाम् एतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुर प्रलाप विवशामालोक्य धाता महीं देवानां वदनानि वीक्ष्य परितो दध्यौ भवन्तं हरे ऊचे चम्बुजभूरमूनयिसुराः सत्यं धरित्र्यावचः नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे शर्वपुरःसरावयमितो गत्वा पयो वारिधिं नत्वा तं स्तुमहे जवादिति ययुः साकं तवाकेतनम् ते मुग्धानिलशालिदुग्धजलधे स्थिरङ्गताः सङ्गताः यावत् त्वत्पदचिन्तनैकमनसस्तावत् सपाथो जभूः त्वद्वाचं हृदये निशम्य सकलानानन्दयन्नोचिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तदाकर्ण्यताम् जाने दीनदशामहं दिविशदां भूमेश्च भीमैर्नृपैः तत्क्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवावृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थमिति त्वदीयवचनं पाथो जभूरुचिवान् श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापितः स्वान्तेष्वीशगतेषु तावक कृपापीयूष तृप्तात्मसु विख्याते मथुरापुरे किल भवत्सान्निध्यपुण्योत्तरे धन्यां देवकनन्दनामुदवहद्राजासशूरात्मजः उद्वाहावसितौ तदीयसहजः कंसोऽथ सम्मानयन् एतौ सूततया गतः पथिरथेभ्यो मोत्थयात्वद्गिरा अस्यास्त्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासात् स तु हन्तुमन्तिकगतां तन्वीं कृपाणीमधात् नारायण अखिल गुरो भगवन् नमस्ते. If you have any question, quickly type it out. I will not take questions from students on audio, and we will have student recitation and question answers next week. So that is it. Ram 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 Sarvebhyah. Shubhamastu. Agrima Saptahante on Saturday evening we will see.